केशायोपवेदिने पुष्टानां पदये नमो नमो भवस्य हेत्यै जगतां पदये नमो नमो रुद्राय ददाविने क्षेत्राणां पदये नमो नमः सूताय गन्त्याय वनानां पदये नमो नमो रोहिताय तपतये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्त्रदायौषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पदये नमो नमः कृष्णवेदाय धावते सत्वरां पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमः ककुपाय निषङ्गिणे तेनानां पदये नमो नमो निषङ्गिणहिषु धिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते सायोनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः सृगाविभ्यो जिगागुंसभ्यो मुष्णतां पदये नमो नमो सिमभ्यो नक्तं चरद्भ्यः प्रकृन्तानां पदये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्जानां पदये नमो नमः इषुमभ्यो धन्माविभ्यश्च वो नमो नमः आतन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च